मन्दिरस्य आकृतिविशेषान् दृष्ट्वा एव वयं ज्ञातुं शक्नुमः यत् ओरिस्साप्रदेशे भवामः इति। अत्र इदानीं वयं लिङ्गराजस्य भगवतः मन्दिरस्य समीपं स्थित्वा इदं चलचित्रमुद्रणं कुर्वन्तः भवामः। भगवद्दर्शनम् अतिसमीचीनतया सुसम्पन्नं। भगवान् अतिसुन्दरः परमेश्वरः विराजते। परमेश्वरं परितः आवरणदेवताः बह्व्यः विराजन्ते। सर्वाः देवताः अधिकृत्य अहम् आचिरादेव पुनः वीडियो करिष्यामि। नमस्कारः। लिङ्गराजस्य भगवतः परिवारदेवताः अधिकृत्य वदामि इति पूर्वतनचलचित्रमुद्रणं समापितवान्, किन्तु ततः प्राक् इदानीं यत्र वयं तिष्ठन्तः भवामः तन्मन्दिरम् अधिकृत्य वक्तव्यमिति इदं चलचित्रमुद्रणं कुर्वन् अस्मि। इदानीं तु वयं भगवतः अनन्तवासुदेवमन्दिरे तिष्ठन्तः भवामः। अत्र यथा ओरिस्सानगरे पुरी पुण्यक्षेत्रे बलभद्रः, जगन्नाथः, सुभद्रा इति त्रयाणां देवतास्वरूपाणां प्राधान्येन उपस्थितिः, तद्वदेव अत्र अनन्ताख्यस्य भगवतः बलभद्रस्यैव एवं वासुदेवस्य जगन्नाथस्थाने वासुदेवः इति मूर्तिविशेषः, अथ च मध्ये सुभद्रा इति। अन्तः गर्भगृहे चलचित्रमुद्रणस्य वा छायाचित्रग्रहणस्य वा इदं नास्ति, अनुमतिर्नास्ति, अतः बहिः स्थित्वा प्रदर्शयन्तः भवामः। अस्य मन्दिरस्य विशेषः कः इत्युक्तौ अत्र प्रसादः सर्वदा प्रदीयते। सर्वदा इत्युक्तौ 24 hours इति वदन्ति। वयम् इदानीं दर्शनं समाप्य एव इदं पश्यामः यत् अत्र दशदशशः मृण्मयेषु घटेषु निवेदनं सततं प्रचलदस्ति। दशदशशः इत्युक्तौ प्रतिक्षणं 10 मृण्मयपात्रेषु अन्नं, व्यञ्जनानि एवं अवलेहः सर्वं दशदशशः मृण्मयघटेषु एवं निवेदनं कृत्वा बहिः आनयन्तः, अन्तः प्रविशन्तः, बहिरानयन्तः एवमेव भक्ताः इत्युक्तौ कैङ्कर्यपराः भागवताग्रेसराः दृश्यन्ते। बहिः गत्वा वयं पश्यामः, तं प्रदेशमपि अहम् अस्मिन्नेव चलचित्रे योजयामि। तत्र भागवताः ये दर्शनार्थिनः आगच्छन्ति भक्ताः, तेभ्यः सर्वेभ्योऽपि 24 hours इति वदन्ति। तत् वस्तुतः वा इति अहम् इतोपि किञ्चित् विचार्य पञ्जीकर्तुम् इच्छामि। एवं प्रसादः विनियुज्यमानः एव दरीदृश्यते। बहु विचित्रमस्ति। तत्र भगवतः विभूतिविशेषं वयं चिन्तयामश्चेत् झटित्येव पुलकाङ्कितत्वम् आवहति अस्माकं शरीरम् इति अवश्यं वक्तव्यमेव। पुलकाङ्किताः भवामः। लिङ्गराजस्य भगवतः परिवारदेवताः अधिकृत्य अनन्तरं वदामि इत्युक्त्वा तदनुक्त्वा अहम् अनन्तवासुदेवमन्दिरम् अधिकृत्य उक्तवान् इति स्मृतवान्। तदत्र इदानीं लिङ्गराजस्य भगवतः परिवारदेवताः अधिकृत्य वदामि। तत्र लिङ्गराजस्य भगवतः एव सर्वादौ दर्शनं कृतम् अस्माभिः। तदनन्तरं प्रदक्षिणं कुर्मः चेत् लिङ्गराजस्यैव परमेश्वरस्य दक्षिणतः एकः अतिसुन्दरः विनायकः वर्तते। तत्र सोपानानां बाहुल्यं, परिमाणेन च तेषां सोपानानां परिमाणं बहु बृहदस्ति। किञ्चित् श्रमेण आरोहणीयम्। अस्मादृशानां क्लेशो नास्ति, किञ्चित् वयसा ज्येष्ठानां वृद्धानां तु महान् क्लेशः भविष्यति। तदनन्तरं तावत् तत्रैव लिङ्गराजस्य पश्चिमतः सुब्रह्मण्यस्य सन्निधिविशेषः वर्तते। अस्माकं प्रदेशेषु तमिळ्नाडु प्रायेण सुब्रह्मण्यः वल्लीदेवसेना सहितः दृश्यते किल, तद्वदत्र नास्ति। अत्र सुब्रह्मण्यः एकाकी विराजते। एवं पुनः उत्तरतः देव्याः पार्वत्याः मन्दिरं, बहु अतिसुन्दरी पार्वती देवी आसीत्। तच्च परिसमाप्य अनन्तरम् अस्माभिः इतरदेवतानां दर्शनार्थं गतं। यथैव अस्माकं प्रदेशेषु इदानीं कपालीश्वरमन्दिरमिति स्वीकुर्मः। तत्र कपालीश्वरः तावत् विराजते मध्ये, परितः इतरदिव्यक्षेत्रस्थानां परमेश्वरस्वरूपाणां सन्निधिविशेषाः दृश्यन्ते इति वयं जानीमः। यथा कपालीश्वरमन्दिरं परितः काशीविश्वनाथस्य सन्निधिविशेषः, एवं
अरुणाचलेश्वरस्य भगवतः सन्निधिविशेषः यथा विराजते तद्वदेव अत्र लिङ्गराजस्य भगवतः सन्निधिं परितः सोमनाथस्य क्वचित् रामनाथस्य एवं काशीविश्वनाथस्य पुनः सन्निधिविशेषाः दृश्यन्ते स्म। एवं तत्र एकः बृहत् वृषभस्वरूपः अर्थात् नन्दिविशेषः वर्तते। तत्र मन्दिरे उक्तवन्तः यत् अस्य वृषभस्य उत्थितिः भवति कलियुगसमाप्तौ, अर्थात् कलियुगान्ते अयं ऋषभदेवः बहिरागत्य तृणानि चरितुम् आरभते यदा तदानीं प्रपञ्चस्य प्रलयः आरब्धः इति अस्माभिर्मन्तव्यमिति। इतोपि एकः विशेषः लिङ्गराजमन्दिरे मया दृष्टः यत् कासाञ्चित् अन्यासां देवतानां स्वरूपानामपि विषये वदामि। लिङ्गस्वरूपः विश्वकर्मा आसीत्। एवं चण्डिकेश्वरस्यापि लिङ्गस्वरूपत्वम् अत्र मया दृष्टम्। अत्यन्तं नूतनमासीत् इदं। भवतामपि नूतनं चेत् सूचयन्तु, नो चेत् एतादृश चण्डिकेश्वरस्य वा विश्वकर्मादि इतरदेवतास्वरूपाणाम् अपि लिङ्गरूपत्वं भवद्भिः पूर्वं दृष्टं चेत् तदपि सूचयन्तु। अयम् एकः विशेषः। इदं सर्वमहं समुद्रतीरे तिष्ठन् कुर्वन् अस्मि। किमर्थम् इत्युक्तौ तत्र मन्दिरस्य अन्तः जङ्गमदूरवाण्याः अनुमतिर्नास्ति। इदानीं तु अत्र समुद्रे क्लेशो नास्ति। अत्र चिलिका लेक् इति सरोवरविशेषः, तत्र आगत्य इदानीं समुद्रतीरे तिष्ठन् अस्य चलचित्रस्य मुद्रणं कुर्वन् अस्मि। अचिरात् एतत् सर्वं योजयित्वा एकं वीडियो रूपेण सम्पादयिष्यामि इति। अग्रिमं स्थलं तावत् जगन्नाथमन्दिरं। यदर्थम् अस्माभिः आगतं, बहोः कालात् जगन्नाथदर्शनं कर्तव्यमित्येव वयं सर्वे प्रतीक्षमाणाः स्मः, विशिष्य मम ज्येष्ठपुत्रः। तथा च तत्र गत्वा तस्मात् स्थलात् अग्रिमं चलचित्रमुद्रणं करोमि इति निवेदयन् अहम् एतावता अत्र समापयामि। स्थलान्तरे मिलामः। जगन्नाथमन्दिरमधिकृत्य वदामीति नौकायां तिष्ठन् अहं निवेदितवान्। किन्तु जगन्नाथमन्दिरं दर्शनं सन्तु समीचीनतया सम्पन्नं, किन्तु जगन्नाथमन्दिरसमीपतः इदम् अप्डेट् कर्तुं न पारितं, यतोहि तत्र जगन्नाथमन्दिरगमनसन्दर्भे महान् सम्मर्दः आसीत्। जङ्गमदूरवाण्यादिकं बहिरेव स्थापयित्वा गन्तव्यमासीत्। बहिरागत्य च यदा अहं चलचित्रमुद्रणं कर्तुम् आरब्धवान् तदानीं जङ्गमदूरवाण्यां स्थलम् अतिन्यूनमासीत्। ततः एव मया तद्विषये निवेदनं कर्तुं न पारितमासीत्। जगन्नाथमन्दिरम् अधिकृत्य वक्तव्यं चेत् महान् सम्मर्दः यत्काले वर्तते तत्काले कैश्चित् पण्डामहोदयैः सह गमनम् उचितं भवति। तत्र अस्माभिः तावत् ह्यः गतं किल, ह्यः 2025 इति वत्सरस्य डिसेम्बर् 30 दिनाङ्कः। यस्मिंश्च दिने वैकुण्ठ एकादशी वर्तते। तथा च वैकुण्ठ एकादशी दिने भगवद्दर्शनार्थं यदा वयं प्रयतामहे किल, तदानीम् अत्यन्तं सम्मर्दः अस्माभिः प्रतीक्षणीयः। सम्मर्दः अत्यधिकः आसीत्। अस्माकं सौभाग्यादेव कश्चन पण्डामहोदयः अस्मान् गृहीतवान्। वयं तावत् 10 जनाः, मम मातुलः मातुलानि, तयोः 2 पुत्रौ, अहं मत्पत्नी, आवयोः 2 पुत्रौ, मम पितरौ इति आहत्य 10 जनाः वयम् अत्र यात्रां कुर्वन्तः भवामः। तत्र जगन्नाथमन्दिरं प्रति गतं तदानीं कश्चन पण्डामहोदयः अस्मान् गृहीतवान्। वयं नूतनाः, तत्र प्रयाणं कुर्वन्तः इतस्ततः पश्यन्तः केचन जनाः एवं दृश्यन्ते इति चेत् ते एव अस्मान् जानन्ति। दृष्ट्वा गृहीत्वा कश्चन महोदयः उक्तवान्, सर्वं दर्शनं सम्पन्नं चेत् अनन्तरं मम कृते या दक्षिणा दातव्या तत् दीयतां, सा दक्षिणा दीयताम् इति निवेदितवान्। बाढमिति अङ्गीकृत्य अस्माभिः गतं।
कुत्र मोबैल् इत्यादिकं स्थापनीयं, कुत्र पादरक्षा स्थापनीया, एवं सर्वं निवेदयन् सः गतवान्। कुत्रचित् सम्मर्दे स्थापितवान् अपि। तत्र किम् इत्युक्तौ तिरुपतिवत् सम्मर्दः सम्यक् आर्गनैस्ड् नास्ति। पश्यन्तु, आर्गनैस्ड् इति आङ्ग्लपदं वदामि। व्यवस्थितः नास्ति सम्मर्दः। किञ्चित् दूरपर्यन्तमेव एकैकशः जनान् प्रेषयन्ति श्रेण्यां, किन्तु मन्दिरस्य अन्तः प्रविश्य कस्माच्चित् प्रदेशात् एवमेव त्यजन्ति। एवं मुक्ताः वयं गच्छामः। तत्र आर्गनैस्ड् अर्थात् व्यवस्थितं नास्ति इत्यतः तस्मिन् अतिमहति सम्मर्दे क्लेशेनैव द्रष्टव्यं वर्तते, किन्तु सः क्लेशः अतिमहान् नास्ति। इत्युक्तौ भगवद्दर्शनदृष्ट्या भगवद्दर्शनं सम्पन्नम् इति यदा चिन्तयामः किल, तदानीं सम्मर्गप्रयुक्तः क्लेशः महते श्रमाय न भवति इत्येव वक्तव्यं। तथा च दर्शनं बहु समीचीनतया कृतं। सः पण्डामहोदयः अस्माभिः सहैव द्वौ आगतवन्तौ वस्तुतः। आदित्याख्यः एकः, अन्यः तस्य नाम विस्मृतवान्। द्वौ अपि सहैव अस्माभिः आगतवन्तौ। मम पुत्रयोः दूरतः सम्यक् उन्नमय्य प्रदर्शितवान् भगवद्दर्शनं सम्पन्नम्। वयं तावत् किञ्चित् समीपदूरं गत्वा महति सम्मर्गेपि श्रमम् अनुभूयापि बहु समीचीनं दर्शनं कृतवन्तः। महान् आनन्दः इदानीमपि अनुभूयते। तस्य दर्शनस्य स्मरणं यदा मया क्रियते तदानीं बहु सन्तोषम् अनुभवामि। इदानीं तद् निवेदयन्नस्मि, तदानीमेव मम पुलकाङ्कितत्वं जायते। बहु समीचीनं दर्शनम्। अनन्तरमपि परिक्रमणं, मन्दिरस्य प्रदक्षिणं सः कारितवान्, यत्र विभिन्नदेवतास्वरूपाणां दर्शनं कारितवान्। इदम् एकम् आश्चर्यकरं वर्तते वस्तु, यत् अस्माकं काञ्चीक्षेत्रे कामाक्षीमन्दिरं यदा वयं गच्छामः तदानीं कामाक्षीमन्दिरस्य अन्तः एव 800 दिव्यदेशेषु भगवतः महाविष्णोः 800 दिव्यदेशाः इति ये उच्यन्ते, तत्र अन्यतमदिव्यदेशः कामाक्षीमन्दिरस्य अन्तः वर्तते। ये तावत् कामाक्ष्याः देव्याः दर्शनं कृतवन्तः ते जानीयुः। तत्र देवीं दृष्ट्वा बहिः आगमनमार्गे एव दर्पणे भगवान् नारायणः द्रष्टव्यः वर्तते। तथा च एकः दिव्यदेशः अन्तः एव यथा वर्तते तथैव जगन्नाथमन्दिरस्य अन्तः देव्याः मन्दिरविशेषः एकः वर्तते। देव्याः दिव्यदेशो नाम शक्तिपीठमिति उच्यते किल, शक्तिपीठेषु अन्यतमं पीठं वर्तते इति उक्तवन्तः। तत्र देव्याः एकः पादः अत्र वर्तते इति उक्त्वा तस्याः देव्याः दर्शनमपि अस्माभिः कृतम्। अनन्तरं भूदेव्याः श्रीदेव्याश्च दर्शनं परिसमाप्य अनन्तरं किञ्चिदिव प्रसादं स्वीकृत्य, एकादशी वर्तते यद्यपि, तथापि एकादशीदिने भगवत्प्रसादः तु अवश्यं स्वीकर्तव्यः, न उदासीनीकर्तव्यः इति तत्रैव क्षेत्रस्य माहात्म्ये अपि वर्तते। तत् एकादशी देवी इति नाम्ना कस्याश्चित् देव्याः एकः सन्निधिविशेषोऽपि तत्र वर्तते। या च देवी एकादशी उपवासे अहं भवामि इति जगन्नाथस्य भगवतः प्रसादम् उदासीनीकृतवती। अतः किञ्चिदिव प्रसादरूपेण नाम आमलकमात्रं प्रसादं स्वीकृत्य बहिः आगतम्। इतरदेवतास्वरूपाणां दर्शनमपि सम्यगेव कृतम्। अत्र बहवः विशेषाः पण्डामहोदयेन निवेदिताः। तत्र तत्क्षेत्रस्य ये तावद् विशेषाः मया स्मर्यन्ते तान् विशेषान् अहं निवेदयामि भवद्भिः सह। तत्र एकः अन्यतमः विशेषः कः इत्युक्तौ, तत्र 55 पदार्थानां निवेदनं प्रतिदिनं भगवतः जगन्नाथस्य क्रियते इति। किमर्थं 55 पदार्थानाम् इति चेत्, तत्र यदा भगवान् वासुदेवः गोवर्धनपर्वतम् उद्धारयन् तत्र गोकुलवासिनां संरक्षणं कुर्वन् आसीत्, तदानीं
यशोदादेवी भगवतः कृते किमपि भोज्यं वस्तु समर्पयितुं न शक्नोति स्म, कुतः सः गोवर्धनपर्वतम् उद्धरन् वर्तते इति कारणतः। देव्याः यशोदायाः तावत् अम्बायाः प्रतिदिनं भगवतः कृष्णस्य बालस्य कृते प्रतिप्रहरम् एकस्मिन् दिने 8 भोज्यवस्तु प्रदीयते इति तस्याः सम्प्रदायः। किन्तु 7 दिनं यावत् भगवान् बालगोपालः किमपि न स्वीकृतवान् इति कृत्वा तत्र प्रतिदिनं 8 पदार्थाः इति गणनया 7 दिनानां मिलित्वा युगपत् तावत् पदार्थान् कृत्वा समर्पितवती इति प्रथा। अत्र तु कुत्रचित् शापिङ्ग् इति नाम्ना ममपि आनीतवन्तः। मम दृष्ट्या तु यद्वस्तु अपेक्षितं तदेव स्वीकर्तव्यं। गृहे बहूनि वस्त्राणि सन्ति, अतः नूतनवस्त्राणां क्रयणपूर्वकं सङ्कलने मम तथा अभिरुचिर्नास्ति। यादृशी अभिरुचिः स्त्रीणां वर्तते। अतः ताभिः सह आगतवान् इत्यतः अहमत्र उपविश्य एतत् चलचित्रस्य मुद्रणं कुर्वन्नस्मि इति निवेदयन् इतः साक्षात् इदानीं चेन्नैनगरं प्रति प्रस्थीयते। विमानेन वयम् आगमनं सङ्कल्पितवन्तः भवामः। जय जगन्नाथ।